ராம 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 ராம. ஸ்ரீமத் வால்மீகி ராமாயணம் சுந்தரகாண்ட பாராயணம் 61st Sargam. Here the Hanuman is destroying the honey forest. All are requested to pray for yourself, your family and the surroundings and the entire universe. Ekashashtidamah sargah madhuvanavangah tato jambavado vagyamagriknandavanogashak angada pramuga veera hanumam cha mahagavihi प्रीतिमन्दस्ततः सर्वे वायुपुत्रपुरःशराः महेन्द्राक्रं परित्यज्य बुब्लुः प्लवकर्षभाः मेरुमन्दरसङ्कासा मद्द इव महाकजाः साधयन्त इवाकाशं महाकाया महापला सबाध्यमानं भूतैस्तमाद्वन्द्वं महाबलं हनुमन्तं महावेगं वहन्त इव तृष्टिभिः राघवे चार्धनिवृत्तिं कर्तुं च परमं यचः समादाय समृद्धार्था कर्मसिद्धिवृन्दना प्रियाज्ञानोन्मुखाः सर्वे सर्वे युद्धाभिनन्दनः सर्वे रामप्रतीकारे निश्चितार्थमनस्विनः प्लवमानाः समुद्बध्यः तदस्ते प्लवमानाः कमुद्बध्य तदस्ते काननौकशः नन्दनो भममा सेतुर्वनं निर्मलद्रुमलायुधम् यद्धन्मधुवनं नाम सुग्रीवस्याभिरक्षितम् अदृश्यं सर्वभूतानां सर्वभूतमनोहरं गायन्ति केचित् प्रणमन्ति केचित् निद्यन्ति केचित् बृहसन्ति केचित् पदन्ति केचित् विसरन्ति केचित् प्लवन्ति केचित् प्रलभन्ति केचित् यत्र शति महावीर्यः सता दधिमुगगभिः मातुलः कविमुग्ध्यस्य सुग्रीवस्य महात्मनः ते दध्वनमुपाकम्य बभूवुः परमोद्घटाः वानरा वानरेन्द्रस्य मनः कान्तदमं महत् तदस्ते वानरा हृष्टा तृष्टा मधुवनं महत् कुमारमभ्यायसन्त मतूनी मतुपिङ्गलाः तदः कुमारास्तान् वृद्धान् जाम्बवद् प्रमुखान् कवीन् हनुमान् यततो तेषां निसर्गं मधुभक्षणे तदर्शानुमता सर्वे सबृहृष्टा वनौकशः मुदिता च तदः केचित् प्रणृध्यन्तो अपवंस्ततः गायन्ति केचित् प्रणमन्ति केचित् निर्द्यन्ति केचित् बृहसन्ति केचित् पदन्ति केचित् विसरन्ति केचित् प्लवन्ति केचित् प्रलभन्ति केचित् परस्परं केचित् पाश्रयन्ते परस्परं केचित् पाक्रमन्ते परस्परं केचित् बभ्रुवन्ते परस्परं केचित् भारमन्ते ध्रुमां ध्रुमं केचित् पित्रवन्ति श्रितौ नगाग्रन्निपतन्ति केचित् महीदलात् केचित् धीर्नवेका महात्रुमाक्रण्यभिः सम्पतन्ति
కాయందమన్య బ్రహసన్నుబైది హసంతమన్య భృరుదన్నుబైది ఋతన్యమన్య ప్రణుదన్నుబైది నతందమన్యః ప్రణదన్నుబైది సమాకుళం దద్గవియన్యమాసినే మధుప్రభానోత్కడసధ్వడసేష్టం నచ్చాత్ర కచ్చిన్న బభూవ మధ్యో నచ్చాత్ర కచ్చిన్న బభూవ తృప్తః తతో వనం తై పరిభష్యమానం త్రుమాం చ విద్వంసిత పత్రపుష్పాన్ సమీక్ష్య గోపాదదివఘ్ననామ నివారయామాస కవిగభీస్తాన్ సతై ప్రవృద్ధైః పరిపర్ధ్యమానో వనస్య గోప్తా హరివీరవృద్ధః సకార భూయో మదిముగ్రతేజ వనస్య రక్షాం ప్రతి వానరేభ్యః ఉవాచ కాంచిత్ పరుషాని తృష్టం అసగ్ధమన్యా చ దళైర్జకాన సమేత్య కైచిత్ కళహం సకార తతైవ సామ్నో భజకామ కాంచిత్ సద్ధైర్మతాత్ సంభరివైర్యభాగ్యైర్పలాచ్చదేన ప్రతివార్యమాణైః ప్రదర్శితౌద్యక్తభయై సమేధ్య ప్రకృష్యతే సాభ్యనవేశ్య దోషం నగైస్తుతంతో దశనైర్దసంతః తలైచ్చ పాదైచ్చ సమాభయంతః మదాత్కభిం తం కవయః సమగ్రాః మహావనం నిర్విషయం చక్రుః ఇతి శ్రీమన్నారాయణే సుందరకాండే ఏకషష్ఠితమః సర్గః. Thus, Srimad Valmiki Ramayanam, Sundarakanda Parayanam, sage Srimad Valmiki clearly explains in this 61st Sargam the Hanuman destroying the honey forest. This is the powerful mantra all are requested to chant. This will protect your family ever. Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram. जय बोल रामचंद्र मूर्ति की जय, जय बोल आंजनेय स्वामी की जय.